ॐ ह्रीं भैरव उवाच। ॐ देवी वक्ष्यामि पूजान्ते शान्तिस्तोत्रमनुत्तमं वीरा येन परमानन्द पदं प्राप्स्यन्ति न स्पृहा। योगिने चक्रमध्यस्थं मातृमण्डलवेष्टितं नमामि शिरसा नाथं भैरवं भैरविप्रियम्। अनादिघोरसंसार व्याधिं ध्वंसे कहेतवे नमः श्रीनाथ वैद्याय कुलोषधनप्रदायिने। आपदो दुरितं रोगा समयाचारुलङ्घनात् ते सर्वेऽत्र व्याप्रुहन्तु दिव्यचक्रस्य मेलनात्। आयुरारोग्य ऐश्वर्यं कीर्तिलाभसुखं जयः कीर्तिन्मनोरथाश्चास्तु पान्तु सर्वाश्च देवताः। सम्पूजकानां प्रतिपालकानां यतियोगीन्द्रतपोधनानां देशस्य राष्ट्रस्य कुलस्य राज्ञा करोतु शान्ति भगवान् कुलेशा। नन्दन्तु साधककुलान् वनदर्शाकाये सृष्ट्याद्यानख्या चतुरक्त महान्वयाये। नन्तन्तु सर्वा कुलकौलरता नदन्तु साधकुलान्वयदर्शकाये सृष्ट्याद्यनाखा चतुरक्तमान्वयाये। नन्दन्तु सर्वकुलकौलरता प्रेप्यन्ते विशेषपदभेकशाम्भवाये। नदन्तु सिद्धगुरवस्वप्गुरुक्रमोघा ज्येष्ठानुगा समयितो बटुकाकूर्वयः। षड्योगिनी प्रवच वीरकुलप्रसूता नन्दन्तु भूमिपतिगोद्विजसाधुलोकाः। नदन्तु नीतिनिपुणा निबद्यनिष्ठा निवरछता निरूपमा निद्रुपवाश्च। नित्या निरन्तरता गुरवो निरीहाः शाक्त्याश्च शान्तमनसो ह्यतशोकशङ्काः। नन्दन्तु योगनिरता कुलयोगयुक्ता आचार्यसामयिकसाधुपुत्रकांश्च। गावो द्विजा युवतयो यतः कूर्मयायो धर्मे भवन्तु निरता गुरुभक्तियुक्ताः। नदन्तु साधककुला ह्यणिमादिनिष्ठाः शापापदन्तु द्विषन्तः कुलयोगिनिपान्। सा शाम्भवे स्फुरकापिमप्यवस्था यश्चां गुरोश्च चरणापचगण्डलभ्यम्। याश्चक्रमकभूमिका वसतयो नाडिषु या संस्थिता या कायद्गुरोम कुपनिलयाया संस्थितो धातुषु। ऊर्ध्ववसोर्मिमिरक्ता निलङ्गा निश्चासवाश्चाश्च यास्ता देव्यो हृपभक्षणयो द्यमवारुस्तं कौरचिता। या दिव्यक्रमपालिका क्षितिगताया देवतास्तु योगा या नित्यं प्रथितप्रभा खिरिगताया मारतश्चाश्रयाः। या यो मामृतमाण्डला मृतमयाया सर्वदा सर्वगास्ताः। सर्वाकुलमार्गपालनपरा शान्तिप्रयच्छन्तु मे। ऊर्ध्वं ब्रह्माण्डतो वा दिवि भूमितले भूतले नलस्ते वा पाताले वा तले वा पनललिलोर्या यत्र कुत्र स्थिता वा क्षेत्रे पीठोपपीठादिषु च कृतपदा धूपदीपादिमांसे। प्रीत्या देव्य सदाव शुभबलिविधिना पान्तु वीरेन्द्रवन्द्याः। ब्रह्मा श्रीशेषदुर्गा गुहवटुगणा भैरवा क्षेत्रपाला। वेतालादित्यरुद्रगणसुगा मुनिसिद्धस्वरो गुह्यकाद्याः भूता गन्धर्वविद्या धर ऋषिपितृयक्षा सुरातिप्रभूता योगेशाश्चरणा किं पुरुषमुनिसुरक्षाश्चक्रमा पान्तु सर्वे। सत्यं चेत् गुरुवाक्येनमेव पितरो देवाश्च तेद्योगिनी प्रीतिश्चेत परदेवता च यदि वेद्वेष्टा प्रणमांश्च चेता। शाक्तेयं यदि दर्शनं भवति चेज्ञया मेषास्ति चेता। सत्यं त्रापि च कौलिकाश्च यदि चेतयास्मे जयत सर्वदा। तृप्यन्तु मातरः सर्वा समुद्रा सगणाधिपाः योगिनः क्षेत्रपालाश्च मम देहे व्यवस्थिताः। शिवाद्यवनिपर्यन्तं ब्रह्मादिस्तत्संयुतं कालाग्निदिवशिवान्तं जज्ञेज्ञेषु ततृप्यतु। पठेद्वेयं न मे वीरान् वीरवन्दनमाचरेत् स्तवेवेत् वीरवान् वीरान् मन्त्रसिद्धिः प्रजायते। मन्त्रसिद्धिः प्रजायते। ॐ नमः इति। ॐ ह्रीं भैरव उवाच। ॐ देवी वक्ष्यामि पूजान्ते शान्तिस्तोत्रमनुत्तमं वीरा येन परमानन्द पदं प्राप्स्यन्ति न स्पृहा। योगिने चक्रमध्यस्थं मातृमण्डलवेष्टितं नमामि शिरसा नाथं भैरवं भैरविप्रियम्। अनादिघोरसंसार व्याधिं ध्वंसेकहेतवे नमः श्रीनाथ वैद्याय कुलोषधनप्रदायिने। आपदो दुरितं रोगा समयाचारुलङ्घनात् ते सर्वेऽत्र व्याप्रुहन्तु दिव्यचक्रस्य मेलनात्। आयुरारोग्य ऐश्वर्यं कीर्तिलाभसुखं जयः कीर्तिन्मनोरथाश्चास्तु पान्तु सर्वाश्च देवताः। सम्पूजकानां प्रतिपालकानां यतियोगीन्द्रतपोधनानां देशस्य राष्ट्रस्य कुलस्य राज्ञा करोतु शान्ति भगवान् कुलेशा। नन्दन्तु साधककुलान् वनदर्शाकाये सृष्ट्याद्यानख्या चतुरक्त महान्वयाये। नन्तन्तु सर्वा कुलकौलरता नदन्तु साधकुलान्वयदर्शकाये सृष्ट्याद्यनाखा चतुरक्तमान्वयाये। नन्दन्तु सर्वकुलकौलरता प्रेप्यन्ते विशेषपदभेकशाम्भवाये। नदन्तु सिद्धगुरवस्वप्गुरुक्रमोघा ज्येष्ठानुगा समयितो बटुकाकूर्वयः। षड्योगिनी प्रवच वीरकुलप्रसूता नन्दन्तु भूमिपतिगोद्विजसाधुलोकाः। नदन्तु नीतिनिपुणा निबद्यनिष्ठा निवरछता निरूपमा निद्रुपवाश्च। नित्या निरन्तरता गुरवो निरीहाः शाक्त्याश्च शान्तमनसो ह्यतशोकशङ्काः। नन्दन्तु योगनिरता कुलयोगयुक्ता आचार्यसामयिकसाधुपुत्रकांश्च। गावो द्विजा युवतयो यतः कूर्मयायो धर्मे भवन्तु निरता गुरुभक्तियुक्ताः। नदन्तु साधककुला ह्यणिमादिनिष्ठाः शापापदन्तु द्विषन्तः कुलयोगिनिपान्। सा शाम्भवे स्फुरकापिमप्यवस्था यश्चां गुरोश्च चरणापचगण्डलभ्यम्। याश्चक्रमकभूमिका वसतयो नाडिषु या संस्थिता। या कायद्गुरोम कुपनिलयाया संस्थितो धातुषु। ऊर्ध्ववसोर्मिमिरक्तानिलङ्गा निश्चासवाश्चाश्च यास्ता देव्यो हृपभक्षणयो द्यमवारुस्तं कौरचिता। या दिव्यक्रमपालिका क्षितिगताया देवतास्तु योगा। या नित्यं प्रथितप्रभा खिरिगताया मारतश्चश्रयाः। या योमामृतमाण्डला मृतमयाया सर्वदा सर्वगास्ताः। सर्वाकुलमार्गपालनपरा शान्तिप्रयच्छन्तु मे। ऊर्ध्वं ब्रह्माण्डतो वा दिवि भूमितले भूतले नलस्ते वा पाताले वा तले वा पनललिलोर्या यत्र कुत्र स्थिता वा। क्षेत्रे पीठोपपीठादिषु च कृतपदा धूपदीपादिमांसे। प्रीत्या देव्य सदाव शुभबलिविधिना पान्तु वीरेन्द्रवन्द्याः। ब्रह्मा श्रीशेषदुर्गा गुहवटुगणा भैरवा क्षेत्रपाला वेतालादित्यरुद्रगणसुगा मुनिसिद्धस्वरो गुह्यकाद्याः। भूता गन्धर्वविद्या धरऋषिपितृयक्षा सुरातिप्रभूता। योगेशाश्चरणा किं पुरुषमुनिसुरक्षाश्चक्रमा पान्तु सर्वे। सत्यं चेद् गुरुवाक्येनमेव पितरो देवाश्च तेद्योगिनी। प्रीतिश्चेत परदेवता च यदि वेद्वेष्टा प्रणमांश्च चेता। शाक्तेयं यदि दर्शनं भवति चेज्ञया मेषास्ति चेता। सत्यं त्रापि च कौलिकाश्च यदि चेतयास्मे जयत सर्वदा। तृप्यन्तु मातरः सर्वा समुद्रा सगणाधिपाः। योगिनः क्षेत्रपालाश्च मम देहे व्यवस्थिताः। शिवाद्यवनिपर्यन्तं ब्रह्मादिस्तत्संयुतं कालाग्निदिवशिवान्तं जज्ञेज्ञेषु ततृप्यतु। पठेद्वेयं न मे वीरान् वीरवन्दनमाचरेत्। स्तवेवेत् वीरवान् वीरान् मन्त्रसिद्धि प्रजायते। मन्त्रसिद्धि प्रजायते। ॐ नम इति। ॐ ह्रीं भैरव उवाच। ॐ देवी वक्ष्यामि पूजान्ते शान्तिस्तोत्रमनुत्तमं। वीरा येन परमानन्द पदं प्राप्स्यन्ति न स्पृहा। योगिने चक्रमध्यस्थं मातृमण्डलवेष्टितं नमामि शिरसा नाथं भैरवं भैरविप्रियम्। अनादिघोरसंसार व्याधिं ध्वंसेकहेतवे नमः श्रीनाथ वैद्याय कुलोषधनप्रदायिने। आपदो दुरितं रोगा समयाचारुलङ्घनात् ते सर्वेऽत्र व्याप्रुहन्तु दिव्यचक्रस्य मेलनात्। आयुरारोग्य ऐश्वर्यं कीर्तिलाभसुखं जयः। कीर्तिन्मनोरथाश्चास्तु पान्तु सर्वाश्च देवताः। सम्पूजकानां प्रतिपालकानां यतियोगीन्द्रतपोधनानां देशस्य राष्ट्रस्य कुलस्य राज्ञा करोतु शान्ति भगवान् कुलेशा। नन्दन्तु साधककुलान् वनदर्शाकाये सृष्ट्याद्यानख्या चतुरक्त महान्वयाये। नन्तन्तु सर्वा कुलकौलरता नदन्तु साधकुलान्वयदर्शकाये। सृष्ट्याद्यनाखा चतुरक्तमान्वयाये नन्दन्तु सर्वकुलकौलरता प्रेप्यन्ते विशेषपदभेकशाम्भवाये नदन्तु सिद्धगुरवस्वप्गुरुक्रमोघा ज्येष्ठानुगा समयितो बटुकाकूर्वयः षड्योगिनी प्रवचवीरकुलप्रसूता नन्दन्तु भूमिपतिगोद्विजसाधुलोकाः नदन्तु नीतिनिपुणा निबद्यनिष्ठा निवरछता निरूपमा निद्रुपवाश्च नित्या निरन्तरता गुरवो निरीहाः शाक्त्याश्च शान्तमनसो ह्यतशोकशङ्काः नन्दन्तु योगनिरता कुलयोगयुक्ता आचार्यसामयिकसाधुपुत्रकांश्च गावो द्विजा युवतयो यतः कूर्मयायो धर्मे भवन्तु निरता गुरुभक्तियुक्ताः नदन्तु साधककुला ह्यणिमादिनिष्ठाः शापापदन्तु द्विषन्तः कुलयोगिनिपान् सा शाम्भवे स्फुरकापिमप्यवस्था यश्चां गुरोश्च चरणापचगण्डलभ्यम् याश्चक्रमकभूमिका वसतयो नाडिषु या संस्थिता या कायद्गुरोम कुपनिलयाया संस्थितो धातुषु ऊर्ध्ववसोर्मिमिरक्तानिलङ्गा निश्चासवाश्चाश्च यास्ता देव्यो हृपभक्षणयो द्यमवारुस्तं कौरचिता या दिव्यक्रमपालिका क्षितिगताया देवतास्तु योगा या नित्यं प्रथितप्रभा क्षिरिगताया मारतश्चाश्रयाः या यो मामृतमाण्डला मृतमयाया सर्वदा सर्वगास्ताः सर्वाकुलमार्गपालनपरा शान्तिप्रयच्छन्तु मे। ऊर्ध्वं ब्रह्माण्डतो वा दिवि भूमितले भूतले नलस्ते वा पाताले वा तले वा पनललिलोर्या यत्र कुत्र स्थिता वा क्षेत्रे पीठोपपीठादिषु च कृतपदा धूपदीपादिमांसे प्रीत्या देव्य सदाव शुभबलिविधिना पान्तु वीरेन्द्रवन्द्याः। ब्रह्मा श्रीशेषदुर्गा गुहवटुगणा भैरवा क्षेत्रपाला वेतालादित्यरुद्रगणसुगा मुनिसिद्धस्वरो गुह्यकाद्याः भूता गन्धर्वविद्या धरऋषिपितृयक्षा सुरातिप्रभूता योगेशाश्चरणा किं पुरुषमुनिसुरक्षाश्चक्रमा पान्तु सर्वे। सत्यं चेत् गुरुवाक्येनमेव पितरो देवाश्च तेद्योगिनी प्रीतिश्चेत परदेवता च यदि वेद्वेष्टा प्रणमांश्च चेता शाक्तेयं यदि दर्शनं भवति चेज्ञया मेषास्ति चेता सत्यं त्रापि च कौलिकाश्च यदि चेतयास्मे जयत सर्वदा। तृप्यन्तु मातरः सर्वा समुद्रा सगणाधिपाः योगिनः क्षेत्रपालाश्च मम देहे व्यवस्थिताः। शिवाद्यवनिपर्यन्तं ब्रह्मादिस्तत्संयुतं कालाग्निदिवशिवान्तं जज्ञेज्ञेषु ततृप्यतु। पठेद्वेयं न मे वीरान् वीरवन्दनमाचरेत् स्तवेवेत् वीरवान् वीरान् मन्त्रसिद्धि प्रजायते। मन्त्रसिद्धि प्रजायते। ॐ नमः इति। ॐ ह्रीं भैरव उवाच। ॐ देवी वक्ष्यामि पूजान्ते। शान्तिस्तोत्रमनुत्तमम्। वीरा येन परमानन्द पदं प्राप्स्यन्ति न स्पृहा। योगिने चक्रमध्यस्थं मातृमण्डलवेष्टितं नमामि शिरसा नाथं भैरवं भैरविप्रियम्। अनादिघोरसंसार व्याधिं ध्वंसे कहेतवे नमः श्रीनाथ वैद्याय कुलोषधनप्रदायिने। आपदो दुरितं रोगा समयाचारुलङ्घनात् ते सर्वेऽत्र व्याप्रुहन्तु दिव्यचक्रस्य मेलनात्। आयुरारोग्य ऐश्वर्यं कीर्तिलाभसुखं जयः कीर्तिन्मनोरथाश्चास्तु पान्तु सर्वाश्च देवताः। सम्पूजकानां प्रतिपालकानां यतियोगीन्द्रतपोधनानां देशस्य राष्ट्रस्य कुलस्य राज्ञा करोतु शान्ति भगवान् कुलेशा। नन्दन्तु साधककुलान् वनदर्शाकाये सृष्ट्याद्यानख्या चतुरक्त महान्वयाये। नन्तन्तु सर्वा कुलकौलरता नदन्तु साधकुलान्वयदर्शकाये सृष्ट्याद्यनाखा चतुरक्तमान्वयाये। नन्दन्तु सर्वकुलकौलरता प्रेप्यन्ते विशेषपदभेकशाम्भवाये। नदन्तु सिद्धगुरवस्वप्गुरुक्रमोघा ज्येष्ठानुगा समयितो बटुकाकूर्वयः। षड्योगिनी प्रवच वीरकुलप्रसूता नन्दन्तु भूमिपतिगोद्विजसाधुलोकाः। नदन्तु नीतिनिपुणा निबद्यनिष्ठा निवरछता निरूपमा निद्रुपवाश्च। नित्या निरन्तरता गुरवो निरीहाः शाक्त्याश्च शान्तमनसो ह्यतशोकशङ्काः। नन्दन्तु योगनिरता कुलयोगयुक्ता आचार्यसामयिकसाधुपुत्रकांश्च। गावो द्विजा युवतयो यतः कूर्मयायो धर्मे भवन्तु निरता गुरुभक्तियुक्ताः। नदन्तु साधककुला ह्यणिमादिनिष्ठाः शापापदन्तु द्विषन्तः कुलयोगिनिपान्। सा शाम्भवे स्फुरकापिमप्यवस्था यश्चां गुरोश्च चरणापचगम्बलभ्यम्। याश्चक्रमकभूमिका वसतयो नाडिषु या संस्थिता या कायद्गुरोम कुपनिलयाया संस्थितो धातुषु। ऊर्ध्ववसोर्मिमिरक्तानिलङ्गा निश्चासवाश्चाश्च यास्ता देव्यो हृपभक्षणयो द्यमवारुस्तं कौरचिता। या दिव्यक्रमपालिका क्षितिगताया देवतास्तु योगा। या नित्यं प्रथितप्रभा क्षिरिगताया मारतश्चाश्रयाः। या योमामृतमाण्डला मृतमयाया सर्वदा सर्वगास्ताः। सर्वाकुलमार्गपालनपरा शान्तिप्रयच्छन्तु मे। ऊर्ध्वं ब्रह्माण्डतो वा दिवि भूमितले भूतले नलस्ते वा पाताले वा तले वा पनललिलोर्या यत्र कुत्र स्थिता वा क्षेत्रे पीठोपपीठादिषु च कृतपदा धूपदीपादिमांसे। प्रीत्या देव्य सदाव शुभबलिविधिना पान्तु वीरेन्द्रवन्द्याः। ब्रह्मा श्रीशेषदुर्गा गुहवटुगणा भैरवा क्षेत्रपाला वेतालादित्यरुद्रगणसुगा मुनिसिद्धस्वरो गुह्यकाद्याः। भूता गन्धर्वविद्या धरऋषिपितृयक्षा सुरातिप्रभूता योगेशाश्चरणा किं पुरुषमुनिसुरक्षाश्चक्रमा पान्तु सर्वे। सत्यं चेत् गुरुवाक्येनमेव पितरो देवाश्च तेद्योगिनी प्रीतिश्चेत परदेवता च यदि वेद्वेष्टा प्रणमांश्च चेता। शाक्तेयं यदि दर्शनं भवति चेज्ञया मेषास्ति चेता। सत्यं त्रापि च कौलिकाश्च यदि चेतयास्मे जयत सर्वदा। तृप्यन्तु मातरः सर्वा समुद्रा सगणाधिपाः योगिनः क्षेत्रपालाश्च मम देहे व्यवस्थिताः। शिवाद्यवनिपर्यन्तं ब्रह्मादिस्तत्संयुतं कालाग्निदिवशिवान्तं जज्ञेज्ञेषु ततृप्यतु। पठेद्वेयं न मे वीरान् वीरवन्दनमाचरेत् स्तवेवेत् वीरवान् वीरान् मन्त्रसिद्धि प्रजायते। मन्त्रसिद्धि प्रजायते। ॐ नम इति। ॐ ह्रीं भैरव उवाच। ॐ देवी वक्ष्यामि पूजान्ते शान्तिस्तोत्रमनुत्तमं वीरा येन परमानन्द पदं प्राप्स्यन्ति न स्पृहा। योगिने चक्रमध्यस्थं मातृमण्डलवेष्टितं नमामि शिरसा नाथं भैरवं भैरविप्रियम्। अनादिघोरसंसार व्याधिं ध्वंसेकहेतवे नमः श्रीनाथ वैद्याय कुलोषधनप्रदायिने। आपदो दुरितं रोगा समयाचारुलङ्घनात् ते सर्वेऽत्र व्याप्रुहन्तु दिव्यचक्रस्य मेलनात्। आयुरारोग्य ऐश्वर्यं कीर्तिलाभसुखं जयः कीर्तिन्मनोरथाश्चास्तु पान्तु सर्वाश्च देवताः। सम्पूजकानां प्रतिपालकानां यतियोगीन्द्रतपोधनानां देशस्य राष्ट्रस्य कुलस्य राज्ञ करोतु शान्ति भगवान् कुलेशा। नन्दन्तु साधककुलान् वनदर्शाकाये सृष्ट्याद्यानख्या चतुरक्त महान्वयाये। नन्तन्तु सर्वा कुलकौलरता नदन्तु साधकुलान्वयदर्शकाये। सृष्ट्याद्यनाखा चतुरक्तमान्वयाये। नन्दन्तु सर्वकुलकौलरता प्रेप्यन्ते विशेषपदभेकशाम्भवाये। नदन्तु सिद्धगुरवस्वप्गुरुक्रमोघा ज्येष्ठानुगा समयितो बटुकाकूर्वयः। षड्योगिनी प्रवच वीरकुलप्रसूता नन्दन्तु भूमिपतिगोत् विजसाधुलोकाः। नदन्तु नीतिनिपुणा निबध्यनिष्ठा निवरछता निरूपमा निद्रुपवाश्च। नित्या निरन्तरता गुरवो निरीहाः शाक्त्याश्च शान्तमनसो ह्यतशोकशङ्काः। नन्दन्तु योगनिरता कुलयोगयुक्ता आचार्यसामयिकसाधुपुत्रकांश्च। गावो द्विजा युवतयो यतः कूर्मयायो धर्मे भवन्तु निरता गुरुभक्तियुक्ताः। नदन्तु साधककुला ह्यणिमादिनिष्ठाः शापापदन्तु द्विषन्तः कुलयोगिनिपान्। सा शाम्भवे स्फुरकापिमप्यवस्था यश्चां गुरोश्च चरणापचगण्डलभ्यम्। याश्चक्रमकभूमिका वसतयो नाडिषु या संस्थिता या कायद्गुरोम। कूपनिलयाया संस्थितो धातुषु। ऊर्ध्ववसोर्मिमिरक्तानिलङ्गा निश्चासवाश्चास्ता देव्यो हृपभक्षणयो द्यमवारुस्तं कौरचिता। या दिव्यक्रमपालिका क्षितिगताया देवतास्तु योगा। या नित्यं प्रथितप्रभा क्षिरिगताया मारतश्चश्रयाः। या यो मामृतमाण्डला मृतमयाया सर्वदा सर्वगास्ताः। सर्वाकुलमार्गपालनपरा शान्तिप्रयच्छन्तु मे। ऊर्ध्वं ब्रह्माण्डतो वा दिवि भूमितले भूतले नलस्ते वा पाताले वा तले वा पनललिलोर्या यत्र कुत्र स्थिता वा। क्षेत्रे पीठोपपीठादिषु च कृतपदा धूपदीपादिमांसे। प्रीत्या देव्य सदाव शुभबलिविधिना पान्तु वीरेन्द्रवन्द्याः। ब्रह्मा श्रीशेषदुर्गा गुहवटुगणा भैरवा क्षेत्रपाला वेतालादित्यरुद्रगणसुगा मुनिसिद्धस्वरो गुह्यकाद्याः। भूता गन्धर्वविद्या धरऋषिपितृयक्षा सुरातिप्रभूता योगेशाश्चरणा किं पुरुषमुनिसुरक्षाश्चक्रमा पान्तु सर्वे। सत्यं चेत् गुरुवाक्येनमेव पितरो देवाश्च तेद्योगिनी। प्रीतिश्चेत परदेवता च यदि वेद्वेष्टा प्रणमांश्च चेता। शाक्तेयं यदि दर्शनं भवति चेज्ञया मेषास्ति चेता। सत्यं त्रापि च कौलिकाश्च यदि चेतयास्मे जयत सर्वदा। तृप्यन्तु मातरः सर्वा समुद्रा सगणाधिपाः। योगिनः क्षेत्रपालाश्च मम देहे व्यवस्थिताः। शिवाद्यवनिपर्यन्तं ब्रह्मादिस्तत्संयुतं कालाग्निदिवशिवान्तं जज्ञेज्ञेषु ततृप्यतु। पठेद्वेयं न मे वीरान् वीरवन्दनमाचरेत्। स्तैवेत् वीरवान् वीरान् मन्त्रसिद्धि प्रजायते। मन्त्रसिद्धि प्रजायते। ॐ नम इति। ॐ ह्रीं भैरव उवाच। ॐ देवी वक्ष्यामि पूजान्ते शान्तिस्तोत्रमनुत्तमं। वीरा येन परमानन्द पदं प्राप्स्यन्ति न स्पृहा। योगिने चक्रमध्यस्थं मातृमण्डलवेष्टितं नमामि शिरसा नाथं भैरवं भैरविप्रियम्। अनादिघोरसंसार व्याधिं ध्वंसे कहेतवे। नमः श्रीनाथ वैद्याय कुलोषधनप्रदायिने। आपदो दुरितं रोगा समयाचारुलङ्घनात्। ते सर्वेऽत्र व्याप्रुहन्तु दिव्यचक्रस्य मेलनात्। आयुरारोग्य ऐश्वर्यं कीर्तिलाभसुखं जयः। कीर्तिन्मनोरथाश्चास्तु पान्तु सर्वाश्च देवताः। सम्पूजकानां प्रतिपालकानां यतियोगीन्द्रतपोधनानां देशस्य राष्ट्रस्य कुलस्य राज्ञा करोतु शान्ति भगवान् कुलेशा। नन्दन्तु साधककुलान् वनदर्शाकाये। सृष्ट्याद्यानख्या चतुरक्त महान्वयाये। नन्तन्तु सर्वा कुलकौलरता नदन्तु साधकुलान्वयदर्शकाये। सृष्ट्याद्यनाखा चतुरक्तमान्वयाये। नन्दन्तु सर्वकुलकौलरता प्रेप्यन्ते। विशेषपदभेकशाम्भवाय। नदन्तु सिद्ध गुरवस्वप्पगुरुक्रमोघा ज्येष्ठानुगा समयितो बटुकाकूर्वयः। षड्योगिनी प्रवच वीरकुलप्रसूता नन्दन्तु भूमिपतिगोद्विजसाधुलोकाः। नदन्तु नीति निपुणा निबद्यनिष्ठा निवरछता निरूपमा निद्रुपवाश्च। नित्या निरन्तरता गुरवो निरीहाः शाक्त्याश्च शान्तमनसो ह्यतशोकशङ्काः। नन्दन्तु योगनिरता कुलयोगयुक्ता आचार्यसामयिकसाधुपुत्रकांश्च। गावो द्विजा युवतयो यतः कूर्मयायो धर्मे भवन्तु निरता गुरुभक्तियुक्ताः। नदन्तु साधककुला ह्यणिमादिनिष्ठाः शापापदन्तु द्विषन्तः कुलयोगिनिपान्। सा शाम्भवे स्फुरकापिमप्यवस्था यश्चां गुरोश्च चरणापचगण्डलभ्यम्। याश्चक्रमकभूमिका वसतयो नाडिषु या संस्थिता या कायद्गुरोम कुपनिलयाया संस्थितो धातुषु। ऊर्ध्ववसोर्मिमिरक्ता निलङ्गा निश्चासवाश्चाश्च यास्ता देव्यो हृपभक्षणयो द्यमवारुस्तं कौरचिता। या दिव्यक्रमपालिका क्षितिगताया देवतास्तु योगा या नित्यं प्रथितप्रभा क्षिरिगताया मारतश्चश्रयाः। या यो मामृतमाण्डला मृतमयाया सर्वदा सर्वगास्ताः। सर्वाकुलमार्गपालनपरा शान्तिप्रयच्छन्तु मे। ऊर्ध्वं ब्रह्माण्डतो वा दिवि भूमितले भूतले नलस्ते वा पाताले वा तले वा पनललिलोर्या यत्र कुत्र स्थिता वा। क्षेत्रे पीठोपपीठादिषु च कृतपदा धूपदीपादिमांसे। प्रीत्या देव्य सदाव शुभबलिविधिना पान्तु वीरेन्द्रवन्द्याः। ब्रह्मा श्रीशेषदुर्गा गुहवटुगणा भैरवा क्षेत्रपाला वेतालादित्यरुद्रगणसुगा मुनिसिद्धस्वरो गुह्यकाद्याः। भूता गन्धर्वविद्या धरऋषिपितृयक्षा सुरातिप्रभूता योगेशाश्चरणा किं पुरुषमुनिसुरक्षाश्चक्रमा पान्तु सर्वे। सत्यं चेत् गुरुवाक्येनमेव पितरो देवाश्च तेद्योगिनी प्रीतिश्चेत परदेवता च यदि वेद्वेष्टा प्रणमांश्च चेता। शाक्तेयं यदि दर्शनं भवति चेज्ञया मेषास्ति चेता। सत्यं त्रापि च कौलिकाश्च यदि चेतयास्मे जयत सर्वदा। तृप्यन्तु मातरः सर्वा समुद्रा सगणाधिपाः योगिनः क्षेत्रपालाश्च मम देहे व्यवस्थिताः। शिवाद्यवनिपर्यन्तं ब्रह्मादिस्तत्संयुतं कालाग्निदिवशिवान्तं जज्ञेज्ञेषु ततृप्यतु। पठेद्वेयं न मे वीरान् वीरवन्दनमाचरेत्। स्तैवेत् वीरवान् वीरान् मन्त्रसिद्धि प्रजायते। मन्त्रसिद्धि प्रजायते। ॐ नम इति। ॐ ह्रीं भैरव उवाच। ॐ देवी वक्ष्यामि पूजान्ते शान्तिस्तोत्रमनुत्तमं। वीरा येन परमानन्द पदं प्राप्स्यन्ति न स्पृहा। योगिने चक्रमध्यस्थं। मातृमण्डलवेष्टितं नमामि शिरसा नाथं भैरवं भैरविप्रियम्। अनादिघोरसंसार व्याधिं ध्वंसे कहेतवे नमः श्रीनाथ वैद्याय कुलोषधनप्रदायिने। आपदो दुरितं रोगा समयाचारुलङ्घनात् ते सर्वेऽत्र व्याप्रुहन्तु दिव्यचक्रस्य मेलनात्। आयुरारोग्य ऐश्वर्यं कीर्तिलाभसुखं जयः कीर्तिन्मनोरथाश्चास्तु पान्तु सर्वाश्च देवताः। सम्पूजकानां प्रतिपालकानां यतियोगीन्द्रतपोधनानां देशस्य राष्ट्रस्य कुलस्य राज्ञा करोतु शान्ति भगवान् कुलेशा। नन्दन्तु साधककुलान् वनदर्शाकाये सृष्ट्याद्यानख्या चतुरक्त महान्वयाये। नन्तन्तु सर्वा कुलकौलरता नदन्तु साधकुलान्वयदर्शकाये सृष्ट्याद्यनाखा चतुरक्तमान्वयाये। नन्दन्तु सर्वकुलकौलरता प्रेप्यन्ते विशेषपदभेकशाम्भवाये। नदन्तु सिद्धगुरवस्वप्गुरुक्रमोघा ज्येष्ठानुगा समयितो बटुकाकूर्वयः। षड्योगिनी प्रवच वीरकुलप्रसूता नन्दन्तु भूमिपतिगोद्विजसाधुलोकाः। नदन्तु नीतिनिपुणा निबद्यनिष्ठा निवरछता निरूपमा निद्रुपवाश्च। नित्या निरन्तरता गुरवो निरीहाः शाक्त्याश्च शान्तमनसो ह्यतशोकशङ्काः। नन्दन्तु योगनिरता कुलयोगयुक्ता आचार्यसामयिकसाधुपुत्रकांश्च। गावो द्विजा युवतयो यतः कूर्मयायो धर्मे भवन्तु निरता गुरुभक्तियुक्ताः। नदन्तु साधककुला ह्यणिमादिनिष्ठाः शापापदन्तु द्विषन्तः कुलयोगिनिपान्। सा शाम्भवे स्फुरकापिमप्यवस्था यश्चां गुरोश्च चरणापचगण्डलभ्यम्। याश्चक्रमकभूमिका वसतयो नाडिषु या संस्थिता या कायद्गुरोम कुपनिलयाया संस्थितो धातुषु। ऊर्ध्ववसोर्मिमिरक्तानिलङ्गा निश्चासवाश्चाश्च यास्ता देव्यो हृपभक्षणयो द्यमवारुस्तं कौरचिता। या दिव्यक्रमपालिका क्षितिगताया देवतास्तु योगा या नित्यं प्रथितप्रभा क्षिरिगताया मारतश्चाश्रयाः। या योमामृतमाण्डला मृतमयाया सर्वदा सर्वगास्ताः। सर्वाकुलमार्गपालनपरा शान्तिप्रयच्छन्तु मे। ऊर्ध्वं ब्रह्माण्डतो वा दिवि भूमितले भूतले नलस्ते वा पाताले वा तले वा पनललिलोर्या यत्र कुत्र स्थिता वा क्षेत्रे पीठोपपीठादिषु च कृतपदा धूपदीपादिमांसे। प्रीत्या देव्य सदाव शुभबलिविधिना पान्तु वीरेन्द्रवन्द्याः। ब्रह्मा श्रीशेषदुर्गा गुहवटुगणा भैरवा क्षेत्रपाला वेतालादित्यरुद्रगणसुगा मुनिसिद्धस्वरो गुह्यकाद्याः। भूता गन्धर्वविद्या धरऋषिपितृयक्षा सुरातिप्रभूता योगेशाश्चरणा किं पुरुषमुनिसुरक्षाश्चक्रमा पान्तु सर्वे। सत्यं चेद् गुरुवाक्येनमेव पितरो देवाश्च तेद्योगिनी प्रीतिश्चेत परदेवता च यदि वेद्वेष्टा प्रणमांश्च चेता। शाक्तेयं यदि दर्शनं भवति चेज्ञया मेषास्ति चेता। सत्यं त्रापि च कौलिकाश्च यदि चेतयास्मे जयत सर्वदा। तृप्यन्तु मातरः सर्वा समुद्रा सगणाधिपाः योगिनः क्षेत्रपालाश्च मम देहे व्यवस्थिताः। शिवाद्यवनिपर्यन्तं ब्रह्मादिस्तत्संयुतं कालाग्निदिवशिवान्तं जज्ञेज्ञेषु ततृप्यतु। पठेद्वेयं न मे वीरान् वीरवन्दनमाचरेत् स्तैवेवेत् वीरवान् वीरान् मन्त्रसिद्धिः प्रजायते। मन्त्रसिद्धिः प्रजायते। ॐ नम इति। ॐ ह्रीं भैरव उवाच। ॐ देवी वक्ष्यामि पूजान्ते शान्तिस्तोत्रमनुत्तमं वीरा येन परमानन्द पदं प्राप्स्यन्ति न स्पृहा। योगिने चक्रमध्यस्थं मातृमण्डलवेष्टितं नमामि शिरसा नाथं भैरवं भैरविप्रियम्। अनादिघोरसंसार व्याधिं ध्वंसेकहेतवे नमः श्रीनाथ वैद्याय कुलोषधनप्रदायिने। आपदो दुरितं रोगा समयाचारुलङ्घनात् ते सर्वेऽत्र व्याप्रुहन्तु दिव्यचक्रस्य मेलनात्। आयुरारोग्य ऐश्वर्यं कीर्तिलाभसुखं जयः कीर्तिन्मनोरथाश्चास्तु पान्तु सर्वाश्च देवताः। सम्पूजकानां प्रतिपालकानां यतियोगीन्द्रतपोधनानां देशस्य राष्ट्रस्य कुलस्य राज्ञा करोतु शान्ति भगवान् कुलेशा। नन्दन्तु साधककुलान् वनदर्शाकाये सृष्ट्याद्यानख्या चतुरक्त महान्वयाये। नन्तन्तु सर्वा कुलकौलरता नदन्तु साधकुलान्वयदर्शकाये सृष्ट्याद्यनाखा चतुरक्तमान्वयाये। नन्दन्तु सर्वकुलकौलरता प्रेप्यन्ते विशेषपदभेकशाम्भवाये। नदन्तु सिद्धगुरवस्वप्गुरुक्रमोघा ज्येष्ठानुगा समयितो बटुकाकूर्वयः। षड्योगिनी प्रवच वीरकुलप्रसूता नन्दन्तु भूमिपतिगोद्विजसाधुलोकाः। नदन्तु नीतिनिपुणा निबद्यनिष्ठा निवरछता निरूपमा निद्रुपवाश्च। नित्या निरन्तरता गुरवो निरीहाः शाक्त्याश्च शान्तमनसो ह्यतशोकशङ्काः। नन्दन्तु योगनिरता कुलयोगयुक्ता आचार्यसामयिकसाधुपुत्रकांश्च। गावो द्विजा युवतयो यतः कूर्मयायो धर्मे भवन्तु निरता गुरुभक्तियुक्ताः। नदन्तु साधककुला ह्यणिमादिनिष्ठाः शापापदन्तु द्विषन्तः कुलयोगिनिपान्। सा शाम्भवे स्फुरकापिमप्यवस्था यश्चां गुरोश्च चरणापचगण्डलभ्यम्। याश्चक्रमकभूमिका वसतयो नाडिषु या संस्थिता या कायद्गुरोम कुपनिलयाया संस्थितो धातुषु। ऊर्ध्ववसोर्मिमिरक्ता निलङ्गा निश्चासवाश्चाश्च यास्ता देव्यो हृपभक्षणयो। द्यमवारसं कौरचिता। या दिव्यक्रमपालिका क्षितिगताया देवतास्तु योगा। या नित्यं प्रथितप्रभा क्षिरिगताया मारतश्चश्रयाः। या योमामृतमाण्डला मृतमयाया सर्वदा सर्वगास्ताः। सर्वाकुलमार्गपालनपरा शान्तिप्रयच्छन्तु मे। ऊर्ध्वं ब्रह्माण्डतो वा दिवि भूमितले भूतले नलस्ते वा पाताले वा तले वा पनललिलोर्या यत्र कुत्र स्थिता वा। क्षेत्रे पीठोपपीठादिषु च कृतपदा धूपदीपादिमांसे। प्रीत्या देव्य सदाव शुभबलिविधिना पान्तु वीरेन्द्रवन्द्याः। ब्रह्मा श्रीशेषदुर्गा गुहवटुगणा भैरवा क्षेत्रपाला वेतालादित्यरुद्रगणसुगा मुनिसिद्धस्वरो गुह्यकाद्याः। भूता गन्धर्वविद्या धरऋषिपितृयक्षा सुरातिप्रभूता योगेशाश्चरणा किं पुरुषमुनिसुरक्षाश्चक्रमा पान्तु सर्वे। सत्यं चेत् गुरुवाक्येनमेव पितरो देवाश्च तेद्योगिनी। प्रीतिश्चेत परदेवता च यदि वेद्वेष्टा प्रणमांश्च चेता। शाक्तेयं यदि दर्शनं भवति चेज्ञया मेषास्ति चेता। सत्यं त्रापि च कौलिकाश्च यदि चेतयास्मे जयत सर्वदा। तृप्यन्तु मातरः सर्वा समुद्रा सगणाधिपाः। योगिनः क्षेत्रपालाश्च मम देहे व्यवस्थिताः। शिवाद्यवनिपर्यन्तं ब्रह्मादिस्तत्संयुतं कालाग्निदिवशिवान्तं जज्ञेज्ञेषु ततृप्यतु। पठेद्वेयं न मे वीरान् वीरवन्दनमाचरेत्। स्तवेवेत् वीरवान् वीरान् मन्त्रसिद्धिः प्रजायते। मन्त्रसिद्धिः प्रजायते। ॐ नम इति। ॐ ह्रीं भैरव उवाच। ॐ देवी वक्ष्यामि पूजान्ते शान्तिस्तोत्रमनुत्तमं। वीरा येन परमानन्द पदं प्राप्स्यन्ति न स्पृहा। योगिने चक्रमध्यस्थं मातृमण्डलवेष्टितं नमामि शिरसा नाथं भैरवं भैरविप्रियम्। अनादिघोरसंसार व्याधिं ध्वंसेकहेतवे नमः श्रीनाथ वैद्याय कुलोषधनप्रदायिने। आपदो दुरितं रोगा समयाचारुलङ्घनात् ते सर्वेऽत्र व्याप्रुहन्तु दिव्यचक्रस्य मेलनात्। आयुरारोग्य ऐश्वर्यं कीर्तिलाभसुखं जयः। कीर्तिन्मनोरथाश्चास्तु पान्तु सर्वाश्च देवताः। सम्पूजकानां प्रतिपालकानां यतियोगीन्द्रतपोधनानां देशस्य राष्ट्रस्य कुलस्य राज्ञा करोतु शान्ति भगवान् कुलेशा। नन्दन्तु साधककुलान् वनदर्शाकाये सृष्ट्याद्यानख्या चतुरक्त महान्वयाये। नन्तन्तु सर्वा कुलकौलरता नदन्तु साधकुलान्वयदर्शकाये। सृष्ट्याद्यनाखा चतुरक्तमान्वयाये। नन्दन्तु सर्वकुलकौलरता प्रेप्यन्ते विशेषपदभेकशाम्भवाये। नदन्तु सिद्धगुरवस्वप्गुरुक्रमोघा ज्येष्ठानुगा समयितो बटुकाकूर्वयः। षड्योगिनी प्रवच वीरकुलप्रसूता। नन्दन्तु भूमिपतिगोद्विजसाधुलोकाः नदन्तु नीति निपुणा निबद्यनिष्ठा। निवरछता निरूपमा निद्रुपवाश्च नित्या निरन्तरता गुरवो निरीहाः। शाक्त्याश्च शान्तमनसो ह्यतशोकशङ्काः नन्दन्तु योगनिरता कुलयोगयुक्ता। आचार्यसामयिकसाधुपुत्रकांश्च गावो द्विजा युवतयो यतः कूर्मयायो। धर्मे भवन्तु निरता गुरुभक्तियुक्ताः नदन्तु साधककुला ह्यणिमादिनिष्ठाः। शापापदन्तु द्विषन्तः कुलयोगिनिपान् सा शाम्भवे स्फुरकापिमप्यवस्था। यश्चां गुरोश्च चरणापचगम्बलभ्यं याश्चक्रमकभूमिका वसतयो नाडिषु या संस्थिता। या कायद्गुरोम कुपनिलयाया संस्थितो धातुषु। ऊर्ध्ववसोर्मिमिरक्ता निलङ्गा निश्चासवाश्चाश्च यास्ता देव्यो हृपभक्षणयो द्यमवारुस्तं कौरचिता। या दिव्यक्रमपालिका क्षितिगताया देवतास्तु योगा। या नित्यं प्रथितप्रभा क्षिरिगताया मारतश्चाश्रयाः। या योमामृतमाण्डला मृतमयाया सर्वदा सर्वगास्ताः। सर्वाकुलमार्गपालनपरा शान्तिप्रयच्छन्तु मे। ऊर्ध्वं ब्रह्माण्डतो वा दिवि भूमितले भूतले नलस्ते वा पाताले वा तले वा पनललिलोर्या यत्र कुत्र स्थिता वा। क्षेत्रे पीठोपपीठादिषु च कृतपदा धूपदीपादिमांसे। प्रीत्या देव्य सदाव शुभबलिविधिना पान्तु वीरेन्द्रवन्द्याः। ब्रह्मा श्रीशेषदुर्गा गुहवटुगणा भैरवा क्षेत्रपाला वेतालादित्यरुद्रगणसुगा मुनिसिद्धस्वरो गुह्यकाद्याः। भूता गन्धर्वविद्या धरऋषिपितृयक्षा सुरातिप्रभूता। योगेशाश्चरणा किं पुरुषमुनिसुरक्षाश्चक्रमा पान्तु सर्वे। सत्यं चेद् गुरुवाक्येनमेव पितरो देवाश्च तेद्योगिनी। प्रीतिश्चेत परदेवता च यदि वेद्वेष्टा प्रणमांश्च चेता। शाक्तेयं यदि दर्शनं भवति चेज्ञया मेषास्ति चेता। सत्यं त्रापि च कौलिकाश्च यदि चेतयास्मे जयत सर्वदा। तृप्यन्तु मातरः सर्वा समुद्रा सगणाधिपाः। योगिनः क्षेत्रपालाश्च मम देहे व्यवस्थिताः। शिवाद्यवनिपर्यन्तं ब्रह्मादिस्तत्संयुतं कालाग्निदिवशिवान्तं जज्ञेज्ञेषु ततृप्यतु। पठेद्वेयं न मे वीरान् वीरवन्दनमाचरेत्। स्तवेवेत् वीरवान् वीरान् मन्त्रसिद्धि प्रजायते। मन्त्रसिद्धि प्रजायते। ॐ नम इति। ॐ ह्रीं भैरव उवाच। ॐ देवी वक्ष्यामि पूजान्ते शान्तिस्तोत्रमनुत्तमं। वीरा येन परमानन्द पदं प्राप्स्यन्ति न स्पृहा। योगिने चक्रमध्यस्थं मातृमण्डलवेष्टितं नमामि शिरसा नाथं भैरवं भैरविप्रियम्। अनादिघोरसंसार व्याधिं ध्वंसेकहेतवे। नमः श्रीनाथवैद्याय कुलोषधनप्रदायिने। आपदो दुरितं रोगा समयाचारुलङ्घनात् ते सर्वेऽत्र व्याप्नुवन्तु दिव्यचक्रस्य मेलनात्। आयुरारोग्य ऐश्वर्यं कीर्तिलाभसुखं जयः। कीर्तिन्मनोरथाश्चास्तु पान्तु सर्वाश्च देवताः। सम्पूजकानां प्रतिपालकानां यतियोगीन्द्रतपोधनानां देशस्य राष्ट्रस्य कुलस्य राज्ञा करोतु शान्ति भगवान् कुलेशा। नन्दन्तु साधककुलान् वनदर्शाकाये सृष्ट्याद्यानख्या चतुरक्त महान्वयाये। नन्दन्तु सर्वा कुलकौलरता नदन्तु साधकुलान्वयदर्शकाये सृष्ट्याद्यनाखा चतुरक्तमान्वयाये। नन्दन्तु सर्वकुलकौलरता प्रेप्यन्ते विशेषपदभेकशाम्भवाये। नदन्तु सिद्धगुरवस्वप्गुरुक्रमोघा ज्येष्ठानुगा समयितो बटुकाकूर्वयः। षड्योगिनी प्रवच वीरकुलप्रसूता नन्दन्तु भूमिपतिगोद्विजसाधुलोकाः। नदन्तु नीतिनिपुणा निबद्यनिष्ठा निवरछता निरूपमा निद्रुपवाश्च। नित्या निरन्तरता गुरवो निरीहाः शाक्त्याश्च शान्तमनसो ह्यतशोकशङ्काः। नन्दन्तु योगनिरता कुलयोगयुक्ता आचार्यसामयिकसाधुपुत्रकांश्च। गावो द्विजा युवतयो यतः कूर्मयायो धर्मे भवन्तु निरता गुरुभक्तियुक्ताः। नदन्तु साधककुला ह्यणिमादिनिष्ठाः शापापदन्तु द्विषन्तः कुलयोगिनिपान्। सा शाम्भवे स्फुरकापिमप्यवस्था यश्चां गुरोश्च चरणापजगम्बलभ्यम्। याश्चक्रमकभूमिका वसतयो नाडिषु या संस्थिता या कायद्गुरोम कुपनिलयाया संस्थितो धातुषु। ऊर्ध्ववसोर्मिमिरक्तानिलङ्गा निश्चासवाश्चाश्च यास्ता देव्यो हृपभक्षणयो द्यमवारुस्तं कौरचिता। या दिव्यक्रमपालिका क्षितिगताया देवतास्तु योगा। या नित्यं प्रथितप्रभा क्षिरिगताया मारतश्चाश्रयाः। या योमामृतमाण्डला मृतमयाया सर्वदा सर्वगास्ताः। सर्वाकुलमार्गपालनपरा शान्तिप्रयच्छन्तु मे। ऊर्ध्वं ब्रह्माण्डतो वा दिवि भूमितले भूतले नलस्ते वा पाताले वा तले वा पनललिलोर्या यत्र कुत्र स्थिता वा क्षेत्रे पीठोपपीठादिषु च कृतपदा धूपदीपादिमांसे। प्रीत्या देव्य सदाव शुभबलिविधिना पान्तु वीरेन्द्रवन्द्याः। ब्रह्मा श्रीशेषदुर्गा गुहवटुगणा भैरवा क्षेत्रपाला वेतालादित्यरुद्रगणसुगा मुनिसिद्धस्वरो गुह्यकाद्याः। भूता गन्धर्वविद्या धरऋषिपितृयक्षा सुरातिप्रभूता योगेशाश्चरणा किं पुरुषमुनिसुरक्षाश्चक्रमा पान्तु सर्वे। सत्यं चेत् गुरुवाक्येनमेव पितरो देवाश्च तेद्योगिनी। प्रीतिश्चेत परदेवता च यदि वेद्वेष्टा प्रणमांश्च चेता। शाक्तेयं यदि दर्शनं भवति चेज्ञया मेषास्ति चेता। सत्यं त्रापि च कौलिकाश्च यदि चेतयास्मे जयत सर्वदा। तृप्यन्तु मातरः सर्वा समुद्रा सगणाधिपाः योगिनः क्षेत्रपालाश्च मम देहे व्यवस्थिताः। शिवाद्यवनिपर्यन्तं ब्रह्मादिस्तत्संयुतं कालाग्निदिवशिवान्तं जज्ञेज्ञेषु ततृप्यतु। पठेद्वेयं न मे वीरान् वीरवन्दनमाचरेत् स्तवेवेत् वीरवान् वीरान् मन्त्रसिद्धिः प्रजायते। मन्त्रसिद्धिः प्रजायते। ॐ नम इति।